श्रीशैलपुत्री देव्यै नमः। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी
सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकारः पातु वदने लावण्यां महेश्वरी। हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता। फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकारः पातु वदने लावण्यां महेश्वरी। हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता। फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं। प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम्। त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम्। चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी। श्रींकारः पातु वदने लावण्यां महेश्वरी। हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता। फट्कारं पातु सर्वाङ्गे सर्वसिद्धिफलप्रदा। या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। वन्दे वाञ्छितलाभाय
चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मा शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु
मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहं ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखी क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहं चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहं ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां
कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा या देवी सर्वभूतेषु मां शैलपुत्रीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं प्रफुल्लवदनां पल्लवधरां कान्तं कपोलां तुङ्गमकुचां कमनीयां लावण्यां स्नेहमुखीं क्षीणमध्यां नितम्बिनीं प्रथमं दुर्गां त्वं हि भवसागरः तारिणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहम् त्रिलोकजननी त्वं हि परमानन्ददायिनी सौभाग्यारोग्यदायिनी शैलपुत्री प्रणमाम्यहम् चराचरेश्वरी त्वं हि महामोहविनाशिनी मुक्तिभुक्तिदायिनी शैलपुत्री प्रणमाम्यहम् ओंकारः मे शिरः पातु मूलाधारनिवासिनी ह्रीङ्कारः पातु ललाटे बीजरूपा महेश्वरी श्रींकारः पातु वदने लावण्यां महेश्वरी हुंकारं पातु हृदयं तारिणीं शक्तिस्वधृता फट्कारं पातु सर्वांगे सर्वसिद्धिफलप्रदा।